नमः। श्री सूक्तम्। ओम हिरण्यवर्णामरणिं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वभ्रुवां रथमध्याम् अस्ति नारदप्रमोदिनीं श्रियं देवीमुपवे श्रीमां देवी जुषतां कांसो स्मृतां हिरण्यराकारां मातं ज्वलन्तीं तीर्थां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो भवे श्रियं चन्द्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोके देवदृष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेधस्यतां त्वं ऋणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोतविल्वा तस्य फलानि तपसा ददन्तु यायन्तरा यस्य वैहा लक्ष्मी उपैतु मां देव सखा कीर्तिः स मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युतिपिपासामलं ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्वृति मे गृहात् गन्धद्वारां ददासा नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहो भवे श्रियं मनसा काममाकुतिं वाचा सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्रीसहितां यशा कर्दमेन वृथा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपाश्रिजन्तु स्निग्धानि चिक्लिता वसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रं पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहाम् आर्द्रं यकर्णीं यष्टिं सुवर्णां यममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासस्वान् विन्देयं पुरुषानहम् यः श्रुति प्रयतो भूत्वा जूयादाज्यमन्नहम् सुक्तं पञ्चदशर्तं च श्रीकामः सततं जपेत् सुक्तं पञ्चदशर्तं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ओम श्री महालक्ष्म्यै नमः।